आर्यसिद्धि श्री हनुमान मंत्रम् त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमम् हनुमान् यत्नमस्ताय दुःखक्षयकरो भव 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 त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमम्
हनुमान् यत्नमास्ताय दुःखक्षयकरो भव त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमम् हनुमान् यत्नमास्ताय दुःखक्षयकरो भव त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमम् हनुमान् यत्नमास्ताय दुःखक्षयकरो भव त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमम् हनुमान् यत्नमास्ताय दुःखक्षयकरो भव त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमम् हनुमान् यत्नमास्ताय दुःखक्षयकरो भव त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमम् हनुमान् यत्नमास्ताय दुःखक्षयकरो भव त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमम् हनुमान् यत्नमास्ताय दुःखक्षयकरो भव त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमम् हनुमान् यत्नमास्ताय दुःखक्षयकरो भव त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमम् हनुमान् यत्नमास्ताय दुःखक्षयकरो भव त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमम् हनुमान् यत्नमास्ताय दुःखक्षयकरो भव त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमम् हनुमान् यत्नमास्ताय दुःखक्षयकरो भव त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमम् हनुमान् यत्नमास्ताय दुःखक्षयकरो भव त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमम् हनुमान् यत्नमास्ताय दुःखक्षयकरो भव त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमम् हनुमान् यत्नमास्ताय दुःखक्षयकरो भव त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमम् हनुमान् यत्नमास्ताय दुःखक्षयकरो भव त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमम् हनुमान् यत्नमास्ताय दुःखक्षयकरो भव त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमम् हनुमान् यत्नमास्ताय दुःखक्षयकरो भव त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमम् हनुमान् यत्नमास्ताय दुःखक्षयकरो भव त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमम् हनुमान् यत्नमास्ताय दुःखक्षयकरो भव त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमम् हनुमान् यत्नमास्ताय दुःखक्षयकरो भव त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमम्
हनुमान् यत्नवास्ताय दुःखक्षयकरो भव।